विद्यवे मानवराय हतवे जिहीरानस्यायीरथः मागोणानस्य मञ्जवे विम्रोलिकाय ते मनोरथी अश्वन्धसन्धीताम् वीरवारुणसीमहे वरायिमे विपन्यवः पतन्ति वस्यायिष्टये वयो न वासतीरुपा कदाक्षत्रश्रियन्नरमावरुणं करामहे मृळीकायोर्चक्षसाम् तदित्सामानमाशा देवेनन्दानप्रयुच्छदः धृतौ राताय दाशुषे वेदायो वीणां पदमन्तरिक्षेण पताता वेदानावस्सामुद्रियाः वेदामासो धृतौ रातो द्वादश प्रजावतः वेदाय उपजायते वेदवादस्य वर्तने मुरोर्विश्वस्यागतः वेदाय विरासते विशासाद धृतौ रातो वरुणः साम्राज्याय सुक्रतुः इदं पित्रे मरुतामुच्यते वचस्वादो स्वालीयोरुद्राय वर्धनम् भोजनं कने गोकायतनाय मृळा इदं पित्रे पित्र इदमिदं पित्रे मरुतां मरुतां पित्र इदमिदं पित्रे मरुतां पित्रे मरुतां मरुतां पित्रे पित्रे मरुताम् उच्यते मरुतां पित्रे पित्रे मरुताम् उच्यते उच्यते मरुतां मरुताम् उच्यते वचो उच्यते मरुतां मरुताम् उच्यते वचः उच्यते वचो उच्यते वचः स्वादो वचः उच्यते वचः स्वादो स्वादो वचो वचः स्वादो स्वादीय स्वादो वचो वचः स्वादो स्वादीयः स्वादो स्वादीय स्वादो स्वादीय रुद्राय स्वादीय स्वादो स्वादीय रुद्राय रुद्राय स्वादीय रुद्राय वर्धनं रुद्राय स्वादीय रुद्राय वर्धनं रुद्राय वर्धनमिति वर्धनम् स्वाजनो नश्चरास्वाजनः चनो नश्चनो मृगामृतनश्चनो मृगा नो मृगामृतनो नो मृतमर्तभोजानम् नो मृतमर्तभोजानम् अमृतमर्तभोजानम् मृतामृतमर्तभोजानम् मने मर्तभोजानम् मृतामृतमर्तभोजानम् मने मर्तभोजानम् मने तोकायत्मने मर्तभोजानम् मने तोकाय मर्तभोजानमिति मर्तभोजानम् मने तोकायत्मने तोकायतनायाय तोकायत्मने तोकायतनायाय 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 देवता सार्वभौम अखिलांड कोटि ब्रह्मांड नायक वेद वेदांत वेद्य पुराण पुरुषोत्तम सपरिवार श्री वेद नारायण प्रभो यजुर्वेद प्रिया देव यजुर्वेद सेवाम् अवधारय गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणस्पत आदशृण्वन्नोतिभिः सीदसादनम् ब्रह्मज्ञानं प्रथमं पुरस्तात् विशेषतस्वरुचो वेन आवः समुद्ध्या उपमा अस्य विष्टाः सतश्च योनिमसतश्च विवः पिता विराजा वृषभोरयीणाम् अन्तरिक्षं विश्वरूपा विवेश तमर्कैरभ्यर्चन्ति वत्सम् ब्रह्मसन्तं ब्रह्मणा वर्धयन्तः ब्रह्मदेवानजनयत ब्रह्मविश्वमिदं जगत् ब्रह्मणः क्षत्रं निर्मितं ब्रह्म ब्राह्मण आत्मना
सार्वभौमा अखिलाण्डकोटिब्रह्माण्डनायका वेदवेदान्तवेद्यपुराणपुरुषोत्तमा सपरिवार श्री वेदनारायण प्रभो सामवेदप्रिया देव सामवेदसेवाम् अवधारय सप्तस्वरे समस्तं यो जगते तच्चराचरं सञ्जीवयति विश्वात्मानमे विश्वप्रसीदतो श्रीगुरुभ्यो नमः हरिः ओम् ॐ नमः सामवेदाय इदान्मे विष्णोः येजात्रामाये त्रायिधानि दाधायि बाधां समो अखिलाण्डकोटिब्रह्माण्डनायका वेदवेदान्तवेद्यपुराणपुरुषोत्तमा सपरिवार श्री वेदनारायण प्रभो अथर्ववेदप्रिया देव अथर्ववेदसेवाम् अवधारय हरिः वेनस्तत पश्यत परमं गुहायद्यत्र विश्वं भवत्येकारूपम् इदं प्रश्नीरदुहच्छायामानाः स्वर्विदोऽभ्यानोषतौराः प्रतद्वोचेदमृतस्य विद्वान् गन्धर्वो धाम परमं गुहायत त्रीणि पदानि निहिता गुहास्य यस्तानि वेद सपि पुष्पिता सत स नब्बिता जनिता स उत बन्धुर्धामानि वेद भुवनानि विश्वा